इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादः। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्रमोदी अद्य मणिपुरस्य इम्फालनगरे अष्टशतोत्तर चतुस्सहस्रकोटिरूप्यकाणां द्वाविंशति विकासपरियोजनानां शिलान्यासम् अकरोत्। सः जनसभां सम्बोधयन् उक्तवान् यत् मणिपुरराज्यं दक्षिणपूर्व एशियादेशानां मुख्यप्रवेशद्वारं भविष्यति। सहैव हि राज्यमिदं आत्मनिर्भर भारताभियानमपि बलं दास्यति। देशे साम्प्रतं यावत् द्विनवति अधिक अष्टशतोत्तरैकसहस्रं ओमिक्रोन रोगस्य प्रकरणानि पुष्टिंगतानि। विगते नक्तन्दिवे सप्तत्रिंशत् सहस्राधिकानि महामार्याः नवानि प्रकरणानि पुष्टिंगतानि। राष्ट्रव्यापी सूच्यौषध प्रयोगाभियानान्तर्गतं साम्प्रतं यावत् सप्ततिलक्षाधिक षड्चत्वारिंशदुत्तरैकशतं कोटिलाभार्थिभ्यः सूच्यौषधं दत्तम्। वरिवर्धमानानि कोविड प्रकरणानि आलक्ष्य राष्ट्रिय राजधानी क्षेत्रे दिल्ल्यां साप्ताहान्तिकं पिधानं निश्चितमस्ति। जोजिला पास इति जम्मू कश्मीरतः लद्दाखगामिनं मार्गं वाहनेभ्यः प्रथमवारं जनवरी मासे उद्घाट्यते। अमेरिका रूस ब्रिटेन फ्रांस चीन देशाः परमाणु शस्त्रास्त्राणां प्रसारेण सह युद्धस्थितिं च वारयितुं सहमताः अभवन्। अपि च द्वितीय क्रिकेट निक्षस्पर्धायाः द्वितीये दिवसे दक्षिण अफ्रीका इति देशः षण्णां धावकानां हानौ सप्तसप्तत्युत्तरैकशत धावनांकाः अरचयत्। प्रियाः श्रोतारः, देशे कोविड महामारी संकटं इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु। सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु, मुखनासिकावरकं धारयन्तु, सामाजिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि सावधानतापि। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी अद्य मणिपुरस्य इम्फालनगरे जनसभां सम्बोधयन् उक्तवान् यत् मणिपुरराज्यं दक्षिणपूर्व एशिया देशानां मुख्यप्रवेशद्वारं भविष्यति। सहैव हि राज्यमिदं आत्मनिर्भर भारताभियानमपि बलं दास्यति। सः इम्फालनगरे अष्टशतोत्तर चतुस्सहस्रकोटिरूप्यकाणां द्वाविंशति विकासपरियोजनानां शिलान्यासम् अकरोत्। मणिपुरे च श्रीमोदी सार्ध अष्टशतोत्तर एकसहस्रकोटिरूप्यकाणां व्ययेन निर्मितानां त्रयोदश विकासपरियोजनानामपि उद्घाटनं कृतवान्। अथ सार्धनवशतोत्तर द्विसहस्रकोटिरूप्यकाणां नव विकासपरियोजनानां आधारशिलां च संस्थापितवान्। एताः विकासपरियोजनाः मार्गीय आधारभूत संरचना सम्बद्धाः, ग्राम्यविकास सम्बद्धाः, आवासीयाः, कला विकास सम्बद्धाः, संस्कृति सम्बद्धाश्च सन्ति। अवसरेऽस्मिन् प्रधानमन्त्री सगर्वं प्रतिपादितवान् यत् भारतीय स्वातन्त्र्य संग्रामे मणिपुरस्य योगदानम् अविस्मरणीयमस्ति। अत्र अनेके स्वतन्त्रता संग्राम सेनानिनः प्रादुर्भूताः च। सः उक्तवान् श्रीमता नेताजी सुभाषचन्द्र बोसवर्येण मणिपुरस्य एव मोइरंग नगरे प्रथमवारं त्रिवर्णध्वजः उत्तोलितः आसीत्। देशे साम्प्रतं यावत् द्विनवति अधिक अष्टशतोत्तरैकसहस्रं ओमिक्रोन रोगस्य प्रकरणानि पुष्टिंगतानि। एतेष् षट्षष्टि अधिक सप्तशतं रोगिण स्वस्था अभवन्। ओमिक्रोन संक्रमणेन सर्वाधिकं ग्रस्तं महाराष्ट्रमस्ति, तत्र अष्टषष्टि अधिक पञ्चशतं ओमिक्रोन प्रकरणानि सन्ति। द्वयाशीति अधिक त्रिशतं ओमिक्रोन संक्रमणस्य प्रकरणानि दिल्ल्यां सन्ति। इदानीं यावत् ओमिक्रोन संक्रमणस्य प्रकरणानि त्रयोविंशतिराज्येभ्यः केन्द्रशासितप्रदेशेभ्यश्च सम्मुखम् आयातानि। अपि च राष्ट्रव्यापि सूच्यौषध प्रयोगाभियानस्य अन्तर्गतं साम्प्रतं यावत् सप्ततिलक्षाधिक षड्चत्वारिंशदुत्तर शतं कोटिलाभार्थिभ्यः सूच्यौषधं दत्तम्। स्वास्थ्यमन्त्रालयः उक्तवान् यत् गते अहोरात्रे सप्तविंशतिसहस्राधिक नवनवतिलक्षजनाः सूच्यौषधं प्राप्तवन्तः।
भारते विगते नत्तन्दिवे सप्तनवति अधिक त्रिशतोत्तर सप्तत्रिंशत् सहस्रं महामार्याः नवानि प्रकरणानि पुष्टिंगतानि। अत्र स्वस्थता प्रतिशतता समेध्य 98.13 परिमिता संजाता अस्ति। संस्कृत वार्तायाः इदं संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। वरिवर्धमानानि कोविड प्रकरणानि आलक्ष्य राष्ट्रिय राजधानी क्षेत्रे दिल्ल्यां साप्ताहान्तिकं पिधानं निश्चितमस्ति, यत्र अत्यावश्यकीं सेवामतिरिच्य दिल्ली प्रशासनस्य अधिकारिणः गृहादेव कार्यं करिष्यन्ति। तत्रैव वैयक्तिक कार्यालयाः 50% क्षमतया सहैव कार्याणि निष्पादयिष्यन्ति। दिल्ल्याः आपत् प्रबन्धन प्राधिकरणस्य अद्य सम्पन्ने उपवेशने निर्णयोऽयं नीतः। दिल्ल्याः उपमुख्यमन्त्री मनीष सिसोदिया वार्ताहरान् अकथयत् यत् सम्मर्दस्य न्यूनतायै वसाख्यानानि लोकयानानि पुनः पूर्णक्षमतया प्रचलिष्यन्ति, परं जनाः विनैव मुखावरकेन यात्रा कर्तुं नानुमताः सन्ति। श्री सिसोदिया उक्तवान् यत् विशेषज्ञानाम् अभिमतमस्ति यत् कोविडस्य नूतन प्रकारस्य ओमिक्रोन इत्यस्य संक्रमण प्रभावः न्यूनः अस्ति। जोजिला पास इति जम्मू कश्मीरतः लद्दाखगामी मार्गम् वाहनेभ्यः प्रथमवारं जनवरी मासे उद्घाट्यते। सम्पर्कसूत्रम् प्रवर्धनत्वेन स्वीकृतेऽस्मिन् उपक्रमे जनवरी मासस्य द्वितीयायां तालिकायां 270 वाहनानि पारंगतानि। अमेरिका, रूस, ब्रिटेन, फ्रांस, चीन देशाः परमाणु शस्त्रास्त्राणां प्रसारेण सह युद्धस्थितिं च वारयितुं सहमताः अभवन्। रूसदेशे प्रकाशिते एकस्मिन् वक्तव्ये उक्तमस्ति यत् एते पञ्च महच्छक्तयः सुरक्षिते परिवेशे कार्यसम्पादनाय परमाणु युद्धसदृशां स्थितिं वारयितुं च मतैक्याः सन्ति। कश्मीर उपत्यकायाम् अद्य कुलगाम जनपदस्य ओकायक क्षेत्रे सुरक्षाबलैः सह जाते संघर्षे द्वौ आततायिनौ निहतौ। कश्मीर क्षेत्रस्य आरक्षी महानिरीक्षकः विजयकुमारः उक्तवान् यत् उभौ आतंकिनौ स्थानीयौ प्रतिबन्धित द रेसिस्टेंस फ्रंट TRF इति संघटनस्य च सदस्यौ आस्ताम्। द्वितीय क्रिकेट निकष स्पर्धायाः द्वितीये दिवसे दक्षिण अफ्रीका इति देशः षण्णां धावकानां हानौ 77.1 धावनांकाः अरचयत्। सम्प्रति सः क्रीडन्नस्ति। जोहानेसबर्गस्य वंडरर्स क्रीडांगणे ह्यः भारतेन 2.2 धावनांकाः समर्जिताः। दक्षिणाफ्रीकायाः तीव्रगत्या प्रक्षेपितानां कन्दुकानां सामुख्यं सफलतया करणे भारतीय क्रीडकाः तथा न सफलाः अभवन्। देशे ह्यस्तनादारभ्य 15 18 किशोरेभ्यः सूच्यौषध प्रदानं प्रारब्धम्। केन्द्रीय स्वास्थ्य मन्त्रालयः उक्तवान् यत् 4.2 वर्षात् प्राक् उत्पन्नाः किशोराः कोविशील्ड सहितं सकलमपि सूच्यौषधं स्वीकर्तुं शक्नुवन्ति। तत्रैव एतस्मात् आयुवर्गात् लघवः 15 17 किशोराः केवलं कोवैक्सीन प्राप्तुं समर्हाः सन्ति। ध्येयं यत् 15 18 आयुवर्गस्य प्रायः 8 किशोराः सूच्यौषध प्राप्त्यर्थं कोविन देवपटले पञ्जीकरणं कृतवन्तः सन्ति। पञ्जीकरणस्य प्रक्रिया जनवरी प्रथम दिनांकात् प्रारब्धा आसीत्। कोविड केन्द्रेषु अपि गत्वा पञ्जीकरण प्रक्रिया कारयितुं शक्यते। प्रशासनिक सूच्यौषध प्रदान केन्द्रेषु निःशुल्कं सूच्यौषधं प्रदीयते। राष्ट्रव्यापि सूच्यौषध प्रयोगाभियानस्य अन्तर्गतं केन्द्रं राज्येभ्यः केन्द्रशासित प्रदेशेभ्यश्च निःशुल्कं कोरोना सूच्यौषधं प्रापयति। वार्ताहरस्य अनुसारं विगते वर्षे जनवरी 16 दिनांके राष्ट्रिय कोविड सूच्यौषध प्रदानस्य अभियानं प्रारब्धम् आसीत् इति वार्ताः।